प्रदाता श्री सूक्त हरि हिरण्यवर्णं हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीमानपगामिनी यस्यां हिरण्यं विन्देयं दामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तल्पयन्तीम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीत्वस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् हरिं हिरण्यवर्णम् हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीमानपगामिनी यस्यां हिरण्यं विन्देयं दामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तल्पयन्तीम्
पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीत्वस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् हरिं हिरण्यवर्णं हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीमानपगामिनी यस्यां हिरण्यं विन्देयं दामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तल्पयन्तीम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्
अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीत्वस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् हरिं हिरण्यवर्णम् हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीमानपगामिनी यस्यां हिरण्यं विन्देयं दामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तल्पयन्तीम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् कां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीत्वस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरिं हिरण्यवर्णम् हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीमानपगामिनी यस्यां हिरण्यं विन्देयं दामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तप्तां तल्पयन्तीम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीत्वसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। लक्ष्मी में जागृता पातु कमल पातु पृष्ठतः नारायणि शीर्षदेशे
सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्ण मानमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कल्पतात् कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूजपत्र समालिख्य रोचना कुङ्कुमेन तु धरणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत्यदि कण्ठे च अथवा वामबाहुके यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तस्तु लभते परमागतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकाया तथा च हरणमध्यतः लक्ष्मी में जागृतः पातु कमल पातु पृष्ठतः नारायण शीर्षदेशे सर्वांगे श्रीस्वरूपिणी पठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शुद्धबुद्ध्याद्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यति रोगी रोगात् विमुच्येत् पठनान्मासमध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन्यतं देहे नाग्निचोरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः
बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्ति सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठ के चैव निश्चल निवसेतुवम्। लक्ष्मी में जागृता पातु कमल पातु पृष्ठता नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्ण मानमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भुजपत्रसमालिख्य रोचना कुङ्कुमेन तु धरणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् कंठे च अथवा वामबाहुके यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतने पठेद्वा पाठयेद्वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकाया तथा च रणमध्यतः लक्ष्मी में जागृतः पातु कमल पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी पठनाधारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्य शुद्धबुद्ध्याद्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं
श्रवणं यति रोगी रोगात् विमुच्येत्। पठनान्मासमभ्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन्यतं गेहे नाग्निचोरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरि आद्या शक्ति सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चलमिवस्य ध्रुवम्। लक्ष्मी में जागृतः पातु कमल पातु पृष्ठतः। नारायणि शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी। कृष्णपरायणा देवी श्रीकृष्ण मानमोहिनी। जयंकरी महारौद्री सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी चित्रकूट निवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचस्यास्य पठनं धनपुत्रविवर्धनं। भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भोजपत्र समालिख्य रोचना कुङ्कुमेन तु। धरणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतने। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि। सर्वपापविमुक्तस्तु लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकाया तथा च रणमध्यतः। लक्ष्मी में जागृतः पातु कमल पातु पृष्ठतः। नारायण शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्।
पुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यति सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्य शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यति रोगी रोगात् विमुच्येत् पठनान्मासमभ्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन्यतं गेहे नाग्निचोरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरि आद्याशक्ति सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चल निवसे ध्रुवम्।